श्रीगणेशाय नमः। श्री उमामहेश्वराभ्यां नमः। श्रीगुरवे नमः। श्रीभैरवाय नमः। श्रीदेव्युवाच। भगवन् सर्ववेत्ता त्वं देवानां प्रीतिदायकं भैरवं कवचं ब्रूहि यदि चास्ति कृपामयि। प्राणतयागं करिष्यामि यदि नो कथयिष्यसि। सत्यं सत्यं पुनः सत्यं सत्यमेव न संशयः। इत्थं देव्या वचः श्रुत्वा रहस्यातिशयं प्रभुः। उवाचदं मजनं तत्र देवदेवो महेश्वरः। ईश्वर उवाच। बाटुकं कवचं दिव्यं शृणु मत्प्राणवल्लभे। चण्डिका तत्र सर्वस्वं बटुकस्य विशेषतः। तत्र मन्त्राद्यक्षरं तु वासुदेवस्वरूपकं शङ्खं वर्णद्वयो ब्रह्मा बटुकश्चन्द्रशेखरः। आपदुद्धारणो देवो भैरवः परिकीर्तितः। प्रवक्ष्यामि समासेन चतुर्वर्गप्रसिद्धये। प्रणवः कामदं विद्या लज्जाबीजं च सिद्धदं। बटुकायेति विज्ञेयं महापातकनाशनम्। आपदुद्धारणायेति तवापदुद्धारणं नृणां। कुरुद्वयं महेशानि मोहने परिकीर्तितं। बटुकाय महेशानि स्तम्भने परिकीर्तितं। लज्जाबीजं तथा विद्यान् भुक्तिदं परिकीर्तितं। द्वाविंशत्यक्षरो मन्त्र क्रमणेन जगदीश्वरी। ॐ ह्रीं बटुकाय आपदुद्धारणाय कुरु कुरु बटुकाय ह्रीं। ॐ अस्य श्री बटुकभैरव ब्रह्मकवचस्य भैरवर्षिः, अनुष्टुप्छन्दः, श्रीबटुकभैरवो देवता। मम श्रीबटुकभैरवप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ पातु नित्यं शिरसा पातु ह्रीं कण्ठदेशके। बटुकाय पातु नाभौ चापदुद्धरणाय च। कुरुद्वयं लिङ्गमूले त्वाधारे बटुकाय च। सर्वदा पातु ह्रीं बीजं बाहोर्युगलमेव च। षडङ्गसहितो देवो नित्यं रक्षतु भैरवः। ॐ ह्रीं बटुकाय सततं सर्वाङ्गं मम सर्वदा। ॐ ह्रीं पादो महाकालो पातु वीरासनो हृदि। ॐ ह्रीं कालशिरः पातु कण्ठदेशे तु भैरवः। गणराट् पातु जिह्वायामष्टाभिः शक्तिभिः सह। ॐ ह्रीं दण्डपाणिर्गुह्यमूले भैरवी सहितस्तथा। ॐ ह्रीं विश्वनाथ सदा पातु सर्वाङ्गं मम सर्वदः। ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चण्डिका। असिताङ्गशिरः पातु ललाटं रुरुभैरवः। ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः। उन्मत्तभैरवः पातु हृदयं मम सर्वदा। ॐ ह्रीं नाभिदेशे कपाली च लिङ्गे भीषणभैरवः। संहारभैरवः पातु मूलाधारं च सर्वदा। ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलं। हंसबीजं पातु हृदि सोऽहं रक्षतु पादयोः। ॐ ह्रीं प्राणापानौ समानं च उदनं व्यानमेव च। रक्षतु द्वारमूले च दशदिक्षु समन्ततः। ॐ ह्रीं प्रणवं पातु सर्वाङ्गं लज्जाबीजं महाभये। इति श्रीब्रह्मकवचं भैरवस्य प्रकीर्तितं चतुर्वर्गप्रतं नित्यं स्वयं देवप्रकाशितं। यः पठेच्छृणुयान्नित्यं धारयेत् कवचोत्तमं। सदानन्दमयो भूत्वा लभते परमं पदं। य इदं कवचं देवी चिन्तयेन्मुखोदितं। कोटिजन्मार्जनं पापं तस्य नश्यति तत्क्षणात्। जलमध्येऽग्निमध्ये वा दुर्गृहे शत्रुसङ्कटे कवचस्मरणाद्देवी सर्वत्र विजयी भवेत्। भक्तियुक्तेन मनसा मनसं पूजयेद्यति। कामतुल्यस्तु नारीणां रिपूणां च यमोपमः। तस्य पादाम्बुजं द्वन्द्वं। राज्ञां मुकुटभूषणं। तस्य भूतिं विलोक्येव कुबेरोऽपि तिरस्कृतः। यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः। इदं कवचमाज्ञात्वा यो जपेद्बटुकं नरः न चाप्नोति फलं तस्य परं नरकमाप्नुयात्। मन्वन्तरत्रयं स्थित्वा तिर्यग्यो निषदायते। इह लोके महारोगी दारिद्र्येणातिपीडितः। शत्रूणां वशगो भूत्वा करपात्री भवेज्जडः। देयं पुत्राय शिष्याय शान्ताय प्रियवादिने कार्पण्यरहितायालं बकुटभक्तिरताय च। यो परागे प्रदाता वै तस्य याति सत्वरम्। आयुर्विद्या यशो धर्मं बलं चैव न संशयः। इति ते कथितं देवी गोपनीयं स्वयोनिवत्। इति श्रीरुद्रयामलोक्तं श्रीबटुकभैरवब्रह्मकवचं सम्पूर्णम्।